हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 31 श्लोका 7 त्वत् पाद अग्रं त्वत्पाद अग्रं त्वत्पादाग्रं त्वत्पादाग्रं निजपदगतं निजपदगतं पुण्डरीकोद्भवः असौ पुण्डरीकोद्भवः असौ पुण्डरीकोद्भवोऽसौ पुण्डरीकोद्भवोऽसौ त्वत्पादाग्रं निजपादगतं पुण्डरीकोद्भवोऽसौ त्वत्पादाग्रं निजपादगतं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैः असिचत् कुण्डीतोयैः असिचत् कुण्डीतोयैरसिचत् कुण्डीतोयैरसिचत् अपुनात् यत् जलम् अपुनात् यत् जलम् अपुनाद्यज्जलम् अपुनाद्यज्जलं विश्वलोकान् विश्वलोकान् कुण्डीतोयैरसिचदपुनाद्यज्जलं विश्वलोकान् कुण्डीतोयैरसिचदपुनाद्यज्जलं विश्वलोकान् त्वत्पादाग्रं निजपादगतं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैरसिचदपुनाद्यज्जलं विश्वलोकान् त्वत्पादाग्रं निजपादगतं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैरसिचदपुनाद्यज्जलं विश्वलोकान् हर्षात् कर्षात् सुबहु ननृते खेचरैः उत्सवे अस्मिन् हर्षात् कर्षात् सुबहु ननृते खेचरैरुत्सवेऽस्मिन् हर्षात् कर्षात् सुबहु ननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनम् अचरत् जाम्बवान् भक्तिशाली भेरी निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली भेरीं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली हर्षात् कोर्षात् सुबहु ननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली हर्षात् कोर्षात् सुबहु ननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली त्वत्पादाग्रं निजपादगतं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैरसिचदपुनाद्यज्जलं विश्वलोकान् हर्षात् कर्षात् सुबहु ननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनचरत् जाम्बवान् भक्तिशाली त्वत्पादाग्रं निजपादगतं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैरसिचदपुनाद्यज्जलं विश्वलोकान् हर्षात् कर्षात् सुबहु ननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली त्वत्पादाग्रं निजपादगतं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैरसिचदपुनाद्यज्जलं विश्वलोकान् हर्षात् कर्षात् सुबहु ननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली त्वत्पादाग्रं निजपादगतं पुण्डरीकोद्भवोऽसौ कुण्डीतोयैरसिचदपुनाद्यज्जलं विश्वलोकान् हर्षात् कर्षात् सुबहु ननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली